मम गुरु शिक्षकः अपि अस्ति चन्दुभाई एटीडी सः मम एतत् सर्वं करोति सः मां पाठितवान् अस्ति अत्र ब्राञ्च् विद्यालयम् एकं डिशानगरे प्रवर्तते तद् सर्वं सः मां चित्रं पाठितवान् अस्ति इदानीं पर्यन्तं सर्वं चित्रमेव करोमि अहं नमो नमः पञ्चवस्तूनि दधि शर्करा मधु पयः दुग्धम् इति पंचामृतम् घृतम् अर्थात घी घृतम चैव